श्रीदुर्गा सप्तशती पंचमोऽध्यायः विनियोगः। ॐ अस्य श्री उत्तरचरित्रस्य रुद्रऋषिः महासरस्वती देवता अनुष्टुप् छन्दः भीमाशक्तिः भ्रामरी बीजं सूर्यस्तत्त्वं सामवेदः स्वरूपं महासरस्वती प्रीत्यर्थी उत्तरचरित्रपाठी विनियोगः। ध्यानम् ॐ घण्टा शूलहलानि शङ्खमुशली चक्रं धनुसायकम् हस्ताब्जैर्दधतिं घनान्तविलस शीतांशुतुल्यप्रभां गौरी देहसमुद्भवां त्रिजगता माधारभूतां पूर्वामत्र सरस्वती मनुभजे शुम्भादिदैत्यार्दिनीम्। ॐ कलिङ्गऋषिरुवाच पुरा शुम्भनिशुम्भाभ्यां मसुराभ्यां सतीपतेः त्रैलोक्यं यज्ञभागास कृता मदबलाश्रयात् तावेव सूर्यतां तद्वदधिकारं तथैनदवम् कौबीरमथयाम्यं च चक्रातिवरुणस्य च तावेव पवनर्धिं च चक्रतुर्वह्निकर्म च ततो देवा विनिर्धूता भ्रष्टराज्या पराजिताः कृताधिकारास्त्रिदशा स्ताभ्यां सर्वे निराकृताः महासुराभ्यां तां देवीं संस्मरन्त्य पराजितां तयास्माकं वरो दत्तो यथा पशु स्मृताखिलाः भवतां नाशयिष्यामि तत्क्षणात् परमापदः इति कृत्वा मतिं देवा हिमवन्तं नगेश्वरं जगमुस्तत्र ततो देवीं विष्णुमायां प्रतुष्टुवुः देवाऊचुः नमो दिव्यै महादिव्यै शिवायै सततं नमः नमः प्रकृत्यै भद्रायै नियता प्रणताश्मतां रौद्रायै नमो नित्यायै गौर्यै धात्र्यै नमो नमः ज्योत्स्नायै चेन्दुरूपिण्यै सुखायै सततं नमः कल्याण्यै प्रणतां वृद्ध्यै सिद्ध्यै कुर्मो नमो नमः नैऋत्यै भूभृतां लक्ष्म्यै सर्वाण्यै ते नमो नमः दुर्गायै दुर्गपारायै सारायै सर्वकारिण्यै ख्यात्यै तथैव कृष्णायै धूम्रायै सततं नमः अतिसौम्यातिरौद्रायै नतास्तस्यै नमो नमः नमो जगत्प्रतिष्ठायै दिव्यै कृत्यै नमो नमः या देवी सर्वभूतेषु विष्णुमायेति शब्दिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु चेतनेत्यभिधीयते नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु क्षुधारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु
शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु तृष्णारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। इन्द्रियाणामधिष्ठात्री भूतानां चाखिलेषु या भूतेषु सततं तस्यै व्याप्तिदिव्यै नमो नमः। चित्रूपेण या कृष्णमेतद्व्याप्य स्थिता जगत् नमस्तस्यै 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 नमो नमः। स्तुता सुरैः पूर्वमभीष्टसंश्रया तथा सुरेन्द्रेण दिनेषु सेविता करोतु सा नः शुभहेतुरीश्वरी शुभानि भद्राण्यविहन्तु तापद। या साम्प्रतं चोद्धतदैत्यतापितैः रश्माभिरेषा च सुरैर्नमस्यति। या च स्मृता तत्क्षणमेव हन्ति न सर्वापदो भक्तिविनम्रमूर्तिभिः। ऋषिरुवाच एवं स्तवादियुक्तानां देवानां तत्र पार्वती स्नातुमभ्याययौतो ये दहनव्या नृपनन्दन। सा ब्रवीतांसुरांशुभ्रूर्भवद्भिस्तूयतीत्रका शरीरकोशतस्यास्या समुद्भूता ब्रवीच्छिवा। स्तोत्रं ममैतत्क्रियते शुम्भदैत्यनिराकृतैः देवैः समेतैः समरे निशुम्भेन पराजितैः। शरीरकोशाद्यत्तस्या पार्वत्या निःसृताम्बिका कौशिकीति समस्तेषु ततो लोकेषु गीयते। तस्यां निर्गतायां तु कृष्णा भूत्सापि पार्वती कालिकेति समाख्याता हिमाचलकृताश्रया। ततोऽम्बिकां परं रूपं बिभ्राणां सुमनोहरं ददर्श चण्डो मुण्डस्य
मृत्युौ शुम्भनिशुम्भयोः ताभ्यां शुम्भाय चाख्याता अतीव सुमनोहरा काप्यास्ते स्त्रीमहाराज भासयन्ती हिमाचलं नैव तादृक्क्वचिद्रूपं दृष्टं केनचिदुत्तमं ज्ञायतां काप्यसौ देवी गृह्यतां चासुरीश्वर स्त्रीरत्नमतिचार्वङ्गी द्योतयन्ती दिशस्विषा सा तु तिष्ठति दैतेन्द्र तां भवान् द्रष्टुमर्हति यानि रत्नानि मणयो गजास्वादीनि वै प्रभो त्रैलोक्ये तु समस्तानि साम्प्रतं भान्ति ते गृहे ऐरावतः समानीतो गजरत्नं पुरन्दरात् पारिजाततरुस्सायं तथैवोच्चैश्रवाहयः विमानं हंससंयुक्तमेततिष्ठति त्यङ्गणे रत्नभूतमिहानीतं यदासीद्वेधशोद्भूतं निधिरेश महापद्म समानीतो धनेश्वरात् किञ्जलकीनीं ददौ चाब्दीर्मालाममलान् पङ्कजां छत्रं तीवारुणं गेहे काञ्चनस्रावितिष्ठति तथायं स्यन्दनवरो य पुरासीत् प्रजापतेः मृत्योरुत्क्रान्तिदानाम शक्तिरीशत्वया हृदा पाशसलिलराजस्य भ्रातुस्तव परिग्रहे निशुम्भस्याब्धिजाताः समस्ता रत्नजातयः वह्निरपि ददौ तुभ्यमग्निशौचे च वाससि एवं दैतेन्द्ररत्नानि समस्तान्याहृतानि ते स्त्रीरत्नमीशा कल्याणी त्वया कस्मान् गृह्यते ऋषिरुवाच निशम्येति वचः शुम्भ स तदा चण्डमुण्डयोः प्रेषयामास सुग्रीवं दूतं दिव्यामहासुरम् इति चेति च वक्तव्या सा गत्वा वचनान्मम यथा चाभीति सम्प्रीत्या तथा कार्यं त्वया लघु स तत्र गत्वा यत्रास्ति शैलो देशेति शोभने सा देवी तां ततः प्राह श्लक्ष्णं मधुरया गिरा दूत उवाच देवी दैतेश्वर शुम्भ त्रैलोक्ये परमेश्वरः दूतोऽहं प्रेषितस्तेन वत्सकाशमिहागतः अव्याहताज्ञ सर्वासु यः सदा देवयोनिषु निर्जिताखिलदैत्यारी स यदाह शृणुष्वतात् मम त्रैलोक्यमखिलां मम देवावसानुगाः यज्ञभागानहं सर्वा नुपाश्रणामि पृथक् पृथक् त्रैलोक्यवररत्नानि मम वश्यान्यशेषतः तथैव गजरत्नं च हृत्वा देवेन्द्रवाहनं क्षीरोदमथनोद्भूतमश्वरत्नं ममामरैः उच्चैः सर्वसंसज्ञं तत्प्रणिपत्य समर्पितां यानि चान्यानि देवेषु गन्धर्वेषु रगेषु च रत्नभूतानि भूतानि तानि मय्येव शोभने स्त्रीरत्नभूतां त्वां देवी लोके मन्यामहे वयं सा त्वमस्मानुपागच्छ यतो रत्नभुजो वयं मां वा ममानुजं वापि निशुम्भमुरुविक्रमं भज त्वं चञ्चलापाङ्गी रत्नभूतासि वै यतः परमैश्वर्यमतुलं प्राप्स्यसि मत्परिग्रहात् एतद्बुद्ध्या समालोच्य मत्परिग्रहतां व्रज ऋषिरुवाच इति उक्ता सा तदा देवी गम्भीरान्तस्मिता जगौ दुर्गा भगवती भद्रा ययेदं धार्यते जगत् देव्युवाच सत्यमुक्तं त्वया नात्र मिथ्या किञ्चित् त्वयोदितं
त्रैलोक्याधिपति शुम्भो निशुम्भस्सापि तादृशः। किं त्वत्र यत् प्रतिज्ञातं मिथ्या तत्क्रियते कथं। श्रूयतामल्पबुद्धित्वात् प्रतिज्ञाया कृता पुरा। यो मां जयति संग्रामे यो मे दर्पं व्यपूहति। यो मे प्रतिबलो लोके स मे भर्ता भविष्यति। तदा गच्छतु शुम्भोऽत्र निशुम्भो वा महासुरः। मां जित्वा किं चिरेणात्र पाणिं गृह्णातु मे लघु। दूत उवाच अवलिप्तासि मय्यं त्वं देवी ब्रूहि ममाग्रतः। त्रैलोक्यैकपुमांस्तिष्ठे दग्रे शुम्भनिशुम्भयोः। अन्येषामपि दैत्यानां सर्वे देवान् वैयुधि। तिष्ठन्ति सम्मुखे देवी किं पुनस्त्रित्वमेकिका। इन्द्राद्या सकला देवास्तस्तुर्येषां न संयुगे। शुम्भादीनां कथं तेषां स्त्रीप्रियास्यसि सम्मुखाम्। सा त्वं गच्छ मयैवोक्ता पार्श्वं शुम्भनिशुम्भयोः। केशाकर्षणनिर्धूत गौरवामागमिष्यसि। दिव्युवाच एवमेतद्बलिशुम्भो निशुम्भस्सातिवीर्यवान्। किं करोमि प्रतिज्ञा मे यदनालोचिता पुरा। स त्वं गच्छ मयोक्तं ते यदि तत्सर्वमादृतः। तदा चक्ष्वासुरेन्द्राय स च युक्तं करोतु तत्। ॐ श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये 5मोऽध्यायः। श्रीदुर्गार्पणमस्तु।